नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतो तैषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः या तैषु शिवतमा शिवम् बभूवते धनुः शिवासरव्याया तवतया नो रुद्रमृडय या ते रुद्रशिवा तनोरघोरापापकासिने तया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसेः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् गुरुमाहि गुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असतो अध्यवोचदधि भक्ता प्रथमो दैव्याभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्थाम्रो अरुणभुत बभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दिक्षो सिता सहस्रसो वैशागुम्भेणैमहे असव्याभसर्पति नीलग्रे भाविलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सधुष्टा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रमुञ्च धन्वनस्त्वमभयो रात्रियोर्ज्याम् याश्च ते हस्तैषवः पराता भगवो वप अवतत्य धनुस्त्वगुम् सहस्राक्षस्य ते शुधे निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् भूत अनेशन्नः शेषव आभुरस्य निषङ्गदिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय दुष्टवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् नृणक्तो विश्वतः अथो य इषुदिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय विशिमते पथीनाम् पतये नमो बभ्रुषाय विव्याधिने नानाम् पतये नमो हरिकेशायोपवीतिरे पुष्टानाम् पतये नमो भवस्य हेचै जगताम् पतये नमो रुद्राय तथा विनेक्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वदानाम् पतये नमो नमः रोहिताय स्थपतये वृक्षाणाम् पतये नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो उच्चैर्घोषाय क्रन्दयते पतेनाम् पतये नमो नमः कृत्रभीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिने स्थेनानाम् पतये नमो निषङ्गिन इषुधिमते तस्कराणाम् पतये नमो वञ्चते परिवञ्चते सायोनाम् पतये नमो निचेरवे परिचयारण्यानाम् पतये नमो स्रुकाभिभ्यो जिगागुंसद्भ्यो मुष्णताम् पतये नमोऽसि मद्भ्यो नक्तञ्जरभ्रप्रवृन्दानाम् पतये नमो उष्णेक्षिणे गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमद्भ्यो दन्द्वाभिभ्यश्च वो नमो आतन्पानेभ्यः प्रतिददानेभ्यश्च वो नमो आयच्छद्भ्यो विसृजद्भ्यश्च वो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो आसीनेभ्यश्च यानेभ्यश्च वो नमो स्वमद्भ्यो जाग्रद्भ्यश्च वो नमस्तिष्ठद्भ्यो
दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविद्यन्तीभ्यश्च वो नमो उगणाभ्यस्तृगुम्हरेभ्यश्च वो नमो वृक्षेभ्यो कृत्सपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यः रथपतिभ्यश्च वो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः इषुगुर्भ्यो दन्वगुर्भ्यश्च वो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमः स्वभ्यस्त्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शपिभिष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आसवेशाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो ॐ जय शिव ओंकारा प्रभु हरि शिव ओंकारा ब्रह्मा विष्णु सदा शिव ब्रह्मा विष्णु सदा शिव अर्धांगी धारा ॐ जय शिव ओंकारा वृषभा